वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एकनिमेषः वयं कियत्पर्यन्तं दृष्टवन्तः? कौमारापूर्ववचने इति तावत्पर्यन्तं दृष्टवन्तः। एकनिमेषः किञ्चित् जलं स्वीकरोमि। कौमारापूर्ववचने इति अस्ति। एकनिमेषः तत्र वयं ह्यः अहम् उक्तवान् कौमारः इति अविभक्तिकः निर्देशः इति मया उक्तं ह्यः। कौमारः इति अविभक्तिकः निर्देशः प्रथमान्तशब्दः इति अस्माभिः ज्ञातव्यम् इति। अर्थात् तत्र लुप्तप्रथमाकः इति भावः, लुप्तप्रथमान्तशब्दः इत्यर्थः। पुनः किम् उक्तम्? अपूर्ववचनस्य अर्थः अपि उक्तः। अपूर्वशब्दः भावप्रधानः। तत्र न पूर्वः पतिः यस्याः सा इति अपूर्वपतिः। ताम् अर्थात् न पूर्वः पतिः यस्याः सा अपूर्वपतिः। तां कुमारीम् उपयतवान् पतिः इत्यर्थे द्वितीयान्तात् कुमारी शब्दात् अण् स्यात् इति एकः अर्थः सूत्रस्य। कः अर्थः? द्वितीयान्तात् कुमारी शब्दात् अण् स्यात् इति एकः अर्थः वस्तुतः निपात्यते। तर्हि कौमारः इति एकं रूपं। कौमारः अपूर्वपतिं कुमारीं पतिः उपपन्नः। अपूर्वपतिं कुमारीं उपयतवान् पतिः इति एकः अर्थः। पुनः कुमारी अपूर्वं पतिम् उपपन्ना इत्यर्थे प्रथमान्तात् कुमारी शब्दात् अन्य स्यात् इति अन्यः अर्थः। इति द्वयम्। प्रथमं किमस्ति? न पूर्वः पतिः यस्याः सा अपूर्वपतिः तां कुमारीम् उपयतवान् पतिः इत्यर्थे कुमारी शब्दात् कौमारः इति शब्दः निष्पाद्यते। पतिः इत्यर्थे कौमारः शब्दः निष्पाद्यते। कुमारी शब्दात् निष्पाद्यते इति कौमारः इत्यर्थः। द्वितीयः अर्थः किमुक्ति? कुमारी अपूर्वं पतिं, कुमारी अपूर्वं पतिम् उपपन्ना। कुमारी अपूर्वं पतिम् उपपन्ना अर्थात् पूर्वं पतिः नासीत्, इदानीम् अपूर्वपतिम् उपपन्ना कुमारी इत्यर्थे कुमारी शब्दः प्रथमान्तशब्दः, तस्मात् कौमारः इति। एवं तत्र द्विधा शब्दस्य किं भवति तत्र उक्तं? पश्यतु एकवारं। कौमार इति अविभक्तिको निर्देशः अपूर्वत्वे निपातनमिदम्। अपूर्वत्वं दर्शयति। अपूर्वपतिं कुमारीं पतिः उपपन्नः इति कौमारः। यद्वा अथवा अपूर्वपतिः कुमारी पतिम् उपपन्ना इति उभयदापि कर्तुं शक्यते। अर्थात् अपूर्वपतिं कुमारीं पतिः उपपन्ना इति भवति, अथवा अपूर्वपतिः कुमारी पतिम् उपपन्ना इत्यपि भवति। उभयदापि भवति। अर्थात् द्वितीयान्तशब्दादपि भवति, प्रथमान्तशब्दादपि भवति इत्यर्थः। समानः अर्थः
अर्थे कोऽपि भेदः नास्ति, केवलं विवक्षा। अपूर्वपतिं कुमारीं पतिः उपपन्नः इति कौमारः। अपूर्वपतिः कुमारी पतिम् उपपन्ना इति कौमारी इति एकः पुल्लिङ्गशब्दः, अपरः स्त्रीलिङ्गशब्दः। तत्र पतिः उपपन्नः सः कौमारः, अत्र कुमारी पतिम् उपपन्ना, तेन कारणेन कौमारी इति भवति। अन्य कोऽपि भेदः नास्ति, उभयत्रापि पतिप्राप्तिरेव विषयः। तेन वाक्यद्वयेपि एकत्र कुमारीं पतिः उपपन्नः इति कौमारः इति पुल्लिङ्गे पतिः अस्ति तद् विशेषणम्, अपरत्र तु अपूर्वपतिः कुमारी पतिम् उपपन्ना इति कौमारी इति तस्य भार्या। कौमारी इत्युक्ते भार्या इत्यर्थः, कौमारः इत्युक्ते पतिः इत्यर्थः। विशिष्टप्रयोगः, कौमारः इति पतिः, कौमारी इत्युक्ते भार्या इत्यर्थः। कारणं निपातितरूपमस्ति, अन्यथा कुमारशब्दात् किं भवति, तत्र तादृश अर्थे तु किं न भवति, कौमारः कौमारी इति पतिः पत्नी इत्यर्थे तु न भवति। तेन कारणेन अयं शब्दः अत्र निपातितः शब्दः, अपूर्वत्वे, अपूर्वत्वे निपातितः शब्दः इति अस्ति। वयम् अग्रे गच्छामः। तत्र उद्धृतम् अमत्रेभ्यः इति सूत्रम्। तत्र उद्धृतम् अमत्रेभ्यः, तत्र उद्धृतम् अमत्रेभ्यः इति पदच्छेदः। तत्र उद्धृतम् इत्यर्थे अमत्रवाचकात् शब्दात्। तत्र किमस्ति एकवारं पश्यामः। अमत्रं नाम भाजनम्। अमत्रं नाम किमस्ति, अमत्रं नाम पात्रविशेषः, भाजनम् इति वदति। अमत्रं भाजनम्, तत्र पश्यतु, अमत्रं भाजनम् इति अस्ति। तत्र उद्धृतम् इत्यर्थे अमत्रवाचकशब्दात् सप्तम्यन्तात् प्रत्ययः स्यात् इत्यर्थः। अण्प्रत्ययः भवति, अण्प्रत्ययः भवति। अमत्रं नाम किम्, अमत्रं भाजनं शरावादिः। शरावः, शरावः इत्युक्ते किं वदामः, गञ्ज इत्यादिकं भवन्तः वदन्ति खलु, शरावः। यदा तण्डुलादिकं पाकं कृत्वा स्थापयति, एकस्मात् पात्रात् अपरत्र स्थापयति, शरावः। तत्र यदा यदा तादृश गञ्ज मध्ये स्थापयति, तर्हि अमत्रं शरावादी, अमत्रं भाजनं शरावादी। अमत्रं भाजनं पात्रम्, अमत्रम् इत्युक्ते पात्रं। तर्हि तत्र किमस्ति, उद्धरतिरिह उद्धरणपूर्वके निधाने वर्तते इति उक्तम्। उद्धरतिरिह, उद्धरतिः इह उद्धरणपूर्वके निधाने वर्तते इति। अर्थात् किमस्ति, तत्र सप्तम्यर्थे पात्रवाची प्रातिपदिकशब्दात् किं, यदा भोजनं भवति, भोजनानन्तरं किं भवति, तत्र यत्किमपि अवशिष्टमस्ति तद् किं करोति, निष्कास्य अपरस्मिन् पात्रे स्थापयति, निष्कास्य अपरस्मिन् पात्रे स्थापयति। निधाने, निधाने वर्तते, तेन अधिकरणं भवति, तत् अधिकरणं भवति। तत्र उद्धृतम्, तत्र उद्धृतम् इति अस्ति। तत्र उद्धृतम् इत्यर्थे इत्युक्ते एकस्मात्, तत्र प्रश्नः एवमस्ति, तत्र सप्तम्यन्तशब्दात् इति भवति खलु, सप्तम्यन्तशब्दात् इति कथं भवति, उद्धरणे पृथक्करणे किं भवति, एकस्मात् पात्रात् स्वीकरोति चेत्
तत्र अपादानत्वं भवितुम् अर्हति खलु अपादानार्थे कथं सप्तमी भवति इति प्रश्नः तदेव ननु उद्धरणे पृथक्करणे अर्थात् उद्धरणं तदा स्वीकरोति पृथक्करणे च किं पृथक्करणे च शरावस्य अपादानत्वाद् कथम् अत्र सप्तमी अत्र कथं सप्तमी प्रयोगः इति सप्तम्यन्तात् प्रातिपदिकात् इति तस्य उत्तरमुक्तम् उद्धरतिरिह इति उद्धरतिरिह उद्धरणपूर्वके निधाने वर्तते उद्धरणपूर्वके निधाने वर्तते अर्थात उद्धरणपूर्वकम् अर्थात जब किमपि उठाते हुए उद्धरणपूर्वक स्वीकृत्य अपरस्मिन् पात्रे स्थापयति इति अत्र निधान निरूपित अधिकरणे सप्तमी अस्ति निधानं यत्र स्थापयति अर्थात इतस्मात् ओदनं स्वीकृत्य अपरस्मिन् पात्रे स्थापयति इति तत् पात्रं वस्तुतः अत्र विवक्षितमस्ति अर्थात एकस्मात् स्वीकृत्य अपरस्मिन् पात्रे स्थापयति निधानं करोति तस्मिन् अर्थे किं भवति अर्थात एकस्मात् एक बर्तन से निकाल कर दूसरे बर्तन में रखना रखा हुआ तादृश स्थापितम् ओदनम् एकस्मात् पात्रात् स्वीकृत्य अपरस्मिन् पात्रे स्थापितम् ओदनम् तर्हि तदर्थं सप्तमी अस्ति अपरस्मिन् पात्रे स्थापितम् ओदनम् तदेव तत्र उक्तं किमस्ति तस्य उदाहरणं किमस्ति तत्र उद्धृतममत्रेभ्यः शरावे उद्धृतः अपरस्मात् पात्रात् स्वीकृत्य तत्र शरावे उद्धृतः शरावे स्थापितः इति तत्र शरावे उद्धृतः तस्मिन् अर्थे शारावः ओदनः इति उदाहरणम् शार उद्धृत्य इत्यस्य अर्थः अस्ति निहितः इत्यर्थः स्थापितः इत्यर्थः उद्धृत्य एकस्मात् पात्रात् स्वीकृत्य शरावे उद्धृतः शरावे स्थापितः इत्यर्थे शराव इति शब्दः शराव इत्यस्य बर्तन गंज इत्यादि अर्थः शरावः शरावः शरावे उद्धृतः इत्यर्थे शराव शब्दात् अनेन सूत्रेण अण् प्रत्ययः भवति आतिवृद्धि शाराव अन्न शाराव अन्न शाराव इति शब्दः स्तण्डिला चैतरि व्रते इति अग्रिमं सूत्रम् स्तण्डिला चैतरि व्रते स्तण्डिलात् चैतरि व्रते इति त्रिपदं सूत्रम् स्तण्डिलात् चैतरि व्रते स्तण्डिलं नाम किमस्ति स्तण्डिले यः शयनं करोति स्तण्डिले शेते इति स्थाण्डिलः स्तण्डिलं नाम किं वदामः कटः कटः इव अस्ति खलु कटः यत्र लघु आस्तरणं यत्र सः यत्र तादृश स्तण्डिले यः शयनं करोति स्तण्डिले शेते इति स्थाण्डिलः तत्र इति अनुवर्तते तत्र इति अनुवर्तते तत्र इति अनुवर्तते
स्तण्डिल शब्दात् सप्तम्यन्तात् व्रतनिमित्तक शयनकर्तरि वाच्ये प्रत्ययः स्यात् इति अर्थः। कस्यापि व्रतरूपेण सः स्तण्डिले एव शयनं करोति इति व्रतनिमित्तक शयनमस्ति। तस्य व्रतं सः स्तण्डिले एव चबूतर् तत्रैव शयनं करोति इति तस्य व्रतः। तर्हि स्तण्डिलशब्दात् सप्तम्यन्तात् व्रतनिमित्तक शयनकर्तरि वाच्ये अण् प्रत्ययः स्यात्। प्रत्ययः स्यात् सामान्य प्रत्ययः अण् प्रत्ययः भवति। तर्हि पश्यतु तत्र स्तण्डिलाद् शयितरि व्रते इति उक्तं। स्तण्डिलः स्ताण्डिलः इति शब्दः। स्ताण्डिलः भिक्षुः। स्ताण्डिलशब्दस्य कः अर्थः? भिक्षुः इत्यर्थः। स्तण्डिले समुदायेन चेत् व्रतं गम्यते। समुदायेन चेत् व्रतं गम्यते इत्यर्थः। अर्थात् यत्र व्रतविशेषस्य प्रतीति भवति तत्रैव यत्र समुदायेन तत्र व्रतं गम्यते। व्रतं गम्यते व्रतं गम्यते इत्युक्ते व्रतविशेषस्य प्रतीति यत्र भवति तत्र इत्यर्थः। केवलं कोऽपि वा गत्वा अहम् एकदिनं तत्र स्तण्डिले शयनं करोमि चेत् स्ताण्डिलः न भवति। स्ताण्डिलः कदा भवति? सः तद् व्रतरूपेण स्वीकृत्य सः तथा करोति तर्हि स्ताण्डिलः। अन्यथा एकदिनम् एककटे उपविष्टः कटे शयनं कृतवान् इति सः स्ताण्डिलः न। तद् व्रतमस्ति, निरन्तरं करोति, तत्रैव स्तण्डिलता भवति। अस्तु, स्तण्डिलशब्दात् अण् प्रत्ययः। स्तण्डिले शेते। स्तण्डिले शेते स्ताण्डिलः अण् प्रत्ययः। अण् प्रत्ययः अधिवृद्धि। अण् प्रत्ययः अधिवृद्धि स्ताण्डिल। स्ताण्डिल स्ताण्डिल आदि अभवत्। स्ताण्डिलः इति रूपं भवति। भिक्षुः इत्यर्थः। इति तत् समाप्तं। तत्र अग्रिमं संस्कृतं भक्षाः। संस्कृतं खादतु इति। संस्कृतं भक्षाः। संस्कृतं भक्षाः इति संस्कृतभाषया सह कोऽपि सम्बन्धः। संस्कृतं भक्षाः तत्र किमस्ति? संस्कृतं भक्षाः इत्यत्र तत्र इति अनुवर्तते अण्। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च सर्वेषाम् अनुवृत्तिः भवति। तत्र इति तद्धितात् इति। सप्तम्यन्तात् अण् स्यात् संस्कृते अर्थे। यत् संस्कृतं भक्षाश्चात् ते स्युः। अर्थात् किमस्ति? कुत्रचित् संस्कृतम् इति। संस्कृतम् इत्युक्ते संस्कारः कृतः इत्यर्थः। भर्जनम् इत्यादिकं। भक्ष्यं यदस्ति तस्य भर्जनं करोति। यदा सप्तम्यन्तात् अण् स्यात् संस्कृते अर्थे। सप्तम्यन् तस्मिन् संस्कृतम् इत्यर्थे। परन्तु यत् संस्कृतं भक्षाः चेत् ते स्युः। अर्थात् तत्र यत् संस्कृतमस्ति तद् भक्ष्ययोग्यमस्ति, भक्ष्यमस्ति, तर्हि अयं विषयः। यदा पश्यतु, भ्राष्ट्रे संस्कृताः। भ्राष्ट्राः यवाः। यवः नाम धान्यविशेषः। यवः खाद्यमस्ति, भक्ष्यमस्ति। तर्हि तत्र यस्मिन् पात्रे वा यस्मिन् संस्कृतं भवति तस्मात् शब्दात् अण् प्रत्ययो भूत्वा शब्दः भवति। यदा भ्राष्ट्रे
संस्कृताः इत्यर्थे भ्राष्ट्राः। यदा वयं पश्यामः किमस्ति वो कलायः कलायः इति वदति। कलायः इत्युक्ते किमस्ति? कलायः इति ग्रौण्ड् नट्, फल्ली, मूङ्गफली, मूङ्गफली इति वदति, मूङ्गफली। भ्राष्ट्राः कलायाः, यदा तद् एवं दृश्यते न मार्गे, तत्र भ्राष्ट्रे सः तद् एवं संस्कारं करोति, तत्र टङ् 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 इति ध्वनिमपि करोति सः। तद् ध्वनि संस्कारार्थं न आवश्यकं, तद् विनापि भवति। भ्राष्ट्रे संस्कृताः इति वदति। भ्राष्ट्रे संस्कृताः भवन्ति यदा तादृश एवं वाहनेषु नयन्ति, तत्र कलायः भवति, चणकः भवति, भिन्न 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 एवं भवति। तत्सर्वं भ्राष्ट्राः, भ्राष्ट्राणि धान्यानि। भ्राष्ट्रे संस्कृताः भ्राष्ट्राः। तर्हि कथं भवति भ्राष्ट्रशब्दः? अकारान्त भ्राष्ट्रशब्दात् अण्प्रत्ययः आदिवृद्धित्वा वृद्धि वर्णः तु तत्र अस्ति एव। भ्राष्ट्रे संस्कृताः भ्राष्ट्र आ, भ्राष्ट्र आ, भ्राष्ट्र यस्येति च इति अकारलोपः भ्राष्ट्र राष्ट्राः इति। अस्तु। अष्टाकपालः इति प्रयोगः अस्ति। अष्टाकपालः पुरोडाशः। पुरोडाशः इति यज्ञस्य हविः। पुरोडाशः यज्ञस्य हविः। तत्र एवं नियमः, अष्टसु कपालेषु संस्कृतः, अष्टपात्रेषु। अत्र एकः विषयः अस्ति। संस्कृतं वक्षाः इति सूत्रे संस्कृतम् इति शब्दः एकवचनमस्ति, वक्षाः इति शब्दः बहुवचनमस्ति। सामान्यतः विशेषणविशेषप्रयोगः यत्र भवति तत्र तु किं भवति, एकस्य प्रयोगः एकवचने, अपरस्य प्रयोगः बहुवचने इति तद् योग्यं नास्ति। तर्हि अत्र एकः विषयः अस्ति। तत्र संस्कृतमिति एकवचने, वक्षाः इति बहुवचने भवति। तद् वस्तुतः सम्यक् एतत् नास्ति। तेन किं ज्ञातव्यं, संस्कृतम् इति जातिवाचकः शब्दः एकवचने प्रयोक्तुं शक्यते। वक्षाः इति वस्तुवाचकः शब्दः तस्य बहुवचने प्रयोगः कृतः। तर्हि प्रथमः शब्दः जातिवाचकः, द्वितीयः शब्दः वस्तुवाचकः। जातिवाचकः शब्दः सर्वदा एकवचने भवति। जातिवाचकशब्दस्य किं नास्ति, बहुत्वं न भवति। जाति अस्ति खलु, तद् एकमेव भवति। गोत्वम् इति भवति, गोत्वानि इति प्रयोगः न भवति। कारण गोत्वम् इति एकमेव अस्ति, जाति एका एव भवति। पुरोडाशः अष्टसु कपालेषु संस्कृतः। अष्टसु कपालेषु संस्कृतः इति अष्टाकपालशब्दः। अष्टन् इति अस्ति वस्तुतः, अष्टन् कपाल इति अस्ति, अष्टन् प्लस् कपाल। तर्हि नकारस्य स्थाने आकारादेशः भवति। अष्टनः कपाले हविषि इति सूत्रमस्ति तत्र। अष्टनः वार्तिकमस्ति, क्षम्यताम्। अष्टनः कपाले हविषि इति नकारस्य स्थाने आत्वं भवति। एवम् अष्टाकपाल इति प्रयोगः। एवम् अष्टाकपाल इति प्रयोगः। अष्टाकपालशब्दात् किं भवति, अण्
तत्र अण् भवति चेदपि तस्य लोपः भवति। तत्र कश्चन नियमः अस्ति, द्विगोः लुगानपत्ये इति सूत्रम्। द्विगोः द्विगुसमासः अस्ति खलु, अष्ट संख्यावाची अस्ति खलु, संख्यावाची द्विगुः। तर्हि तत्र किं भवति, द्विगोः लुक् अनपत्ये, अपत्येतरे अर्थे तत्र किं भवति, द्विगुसमासे यः तद्धितप्रत्ययः विहितः अस्ति तस्य किं भवति, लुक् लोपः भवति। द्विगोः लुक् अनपत्ये इति अस्ति। द्विगोः लुक् अनपत्ये, द्विगोः लुक् अनपत्ये इति सूत्रेण अण् प्रत्ययस्य लुक् लोपः। तर्हि कथं भवति, अष्टाकपाल इत्येव भवति, अष्टाकपाल इत्येव भवति। अष्टाकपालः पुरुषः। अग्रिमं शूलोखाद्यत् इति सूत्रम्। शूलोखाद्यत् अणः अपवादः, अण् प्रत्ययस्य अपवादं सूत्रम्, अण् प्रत्ययस्य अपवादं सूत्रमस्ति। अणः अपवादः। शूल शब्दः अस्ति, अपरः शब्दः कः अस्ति, उख। शूल शब्दः अस्ति, उख इत्यपि शब्दः अस्ति। उख इति पात्रविशेषः। तव इत्यादिकं वदन्ति खलु, तव, उख इति तव। तत्र केवलमस्ति, शूले संस्कृतम्। अरे पुरातन एवं भवन्ति खलु, तद् मांसादिकं किं कुर्वन्ति, शूलम् आरोप्य एवं तत्र भर्जनं करोति, तदेव किं भवति, शूले संस्कृतम् इति अस्ति। शूले संस्कृतम् इति यत् प्रत्ययः भवति। तत्र सूत्रार्थः तु किं भवति, शूल किमस्ति, उखापात्रविषय समाहारद्वन्द्वात् पञ्चमी तत्र संस्कृतं पक्षः इति च अनुवर्तते। सप्तम्यन्तात् शूलशब्दात् उखाशब्दात् च संस्कृतं पक्षः इत्यर्थे यत् स्यात् इत्यर्थः। सूत्रार्थं पश्यतु, सूत्रार्थः दत्तः अस्ति, सप्तम्यन्तात्, सप्तम्यन्तशब्दाः, सप्तम्यन्तात् शूलशब्द, सप्तम्यन्तात् शूलाद् इति अस्ति, सप्तम्यन्तात् शूलशब्दात् उखाशब्दात् च संस्कृतं पक्षाः इत्यर्थे यत् प्रत्ययः स्यात्, यत् प्रत्ययः स्यात्, यत् प्रत्ययः स्यात्। तर्हि पश्यतु, उदाहरणं किमस्ति, उदाहरणमस्ति, प्रथमम् उदाहरणमस्ति किं, शूले संस्कृतं शूल्यं मांसम् इत्यर्थः। शूले संस्कृतम् इत्यर्थे शूलशब्दात् यत् प्रत्ययः, मांसम् इति विशेष्यं, तस्य विशेषणमस्ति शूल्यम्। शूलशब्दात् यत् प्रत्ययः, तकारस्य लोपः, शूल या यस्य इति च इति सूत्रेण अकारलोपः, शूल या शूल्य इति प्रातिपदिकं। तस्मात् सुप्रत्यये हमादेशे शूल्यम् इति भवति।